चरकसंहिता चिकित्सास्थानं त्रयोदशोऽध्यायः। उदरचिकित्सितम्। अथात उदरचिकित्सितं व्याख्यास्यामः इति स्मः भगवान् आत्रेयः। सिद्धविद्याधराकीर्णे कैलासे नन्दनोपमे तप्यमानं तपस्तीव्रं साक्षाद्धर्ममिव स्थितम्। आयुर्वेदविदां श्रेष्ठं भिषग्विद्याप्रवर्तकं पुनर्वसुञ्जितात्मानमग्निवेशो ब्रवीद्वचः। भगवन्नुदरैर्दुःखैर्दृश्यन्ते ह्यर्दिता नराः शुष्कवक्त्राः कृशैर्गात्रैराध्मातोदरकुक्षयः। प्रनष्टाग्निबलाहाराः सर्वचेष्टास्वनीश्वराः दीनाः प्रतिक्रियाभावाज्जहतोऽसु ननाथवत्। तेषामायतनं संख्यां प्राग्रूपाकृतिभेषजं यथावत् श्रोतुमिच्छामि गुरुणा सम्यगीरितम्। सर्वभूतहितायर्षिः शिष्येणैवं प्रचोदितः सर्वभूतहितं वाक्यं व्याहर्तुमुपचक्रमे। अग्निदोषान् मनुष्याणां रोगसङ्घाः पृथग्विधाः मलवृद्ध्या प्रवर्तन्ते विशेषेणोदराणि तु। मन्देग्नौ मलिनैर्भुक्तैरपाकात् दोषसञ्चयः प्राणाग्न्यपानान् सन्दूष्य मार्गान् रुद्ध्वाधरोत्तरान्। त्वङ्मांसान्तरमागम्य कुक्षिमात्मापयन् भृशं जनयत्युदरं तस्य हेतुं शृणु सलक्षणम्। अत्युष्णलवणक्षारविदाह्यम्लगराशनात् मिथ्यासंसर्जनाद् रूक्षविरुद्धाशुचिभोजनात् प्लीहार्षो ग्रहणीदोषकर्शनात् कर्मविभ्रमात् क्लिष्टानामप्रतीकाराद् रौक्षाद्वेगविधारणात् स्रोतसान् दूषणादामात् संक्षोभादतिपूर्णात् अर्शोबालशकृद्रोधादन्त्रस्फुटनभेदनात् अतिसञ्चितदोषाणां पापं कर्म च कुर्वताम् उदराण्युपजायन्ते मन्दाग्नीनां विशेषतः। क्षुन्नाशः स्वाद्वतिस्निग्धः गुर्वन्नं पच्यते चिरात् भुक्तं विदह्यते सर्वं जीर्णाजीर्णं न वेत्ति च। सहते नातिसौहित्यमीषच्छोफश्च पादयोः शश्वद्बलक्षयोल्पेऽपि व्यायामे श्वासमृच्छति। वृद्धिः पुरीषनिचयो रूक्षोदावर्तहेतुका बस्तिसन्धौ रुगात्मानं वर्धते पाट्यतेऽपि च। आतन्यते च जठरमपि लघ्वल्पभोजनात् राजीजन्म वलीनाश इति लिङ्गं भविष्यताम्। रुद्ध्वा स्वेदाम्बुवाहिनी दोषाः स्रोतांसि सञ्चिताः प्राणाग्न्यपानान् सन्दूष्य जनयन्त्युदरं नृणाम्। कुक्षेरात्मानमाटोपः शोफः पादकरस्य च मन्दोऽग्निः श्लक्ष्णगण्डत्वं कार्श्यं चोदरलक्षणम्। पृथग्दोषैः समस्तैश्च प्लीहबद्धक्षतोदकैः सम्भवन्त्युदराण्यष्टौ तेषां लिङ्गं पृथक् शृणु। रूक्षाल्पभोजनायास वेगोदावर्तकर्शनैः वायुः प्रकुपितः कुक्षिहृद्बस्तिगुदमार्गगः हत्वाग्निं कफमुद्धूय तेन रुद्धगतिस्ततः आचिनोत्युदरं जन्तोस्त्वं मांसान्तरमाश्रितः। तस्य रूपाणि कुक्षिपाणिपादवृषणश्वयथुः उदरविपाटनम् अनियतौ च वृद्धिर्हासौ कुक्षिपार्श्वशूलोदावर्ताङ्गमर्द पर्वभेदशुष्ककार्शदौर्बल्य अरोचकाविपाकाः अधोगुरुत्वं वातवर्चो मूत्रसङ्गः श्यावारुणत्वं च नखनयनवदनत्वं मूत्रवर्चसाम् अपि चोदरं तन्वसितराजीशिरा सन्ततम् आहतमात्मा तद्धृतिशब्दवद्भवति वायुश्चोर्ध्वमधस्तिर्यक् च सशूलशब्दश्चरति एतद्वातोदरमिति विद्यात्। कट्वम्ललवणात्युष्ण तीक्ष्णाग्न्यातपसेवनैः विदाह्यध्यशनाजीर्णैश्चाशुपित्तं समाचितम्। प्राप्यानिलकफौ रुद्ध्वा मार्गमुन्मार्गमास्थितं निहन्त्यामाशये वह्निं जनयत्युदरं ततः।
तस्य रूपाणि दाहज्वरतृष्णामूर्च्छातिसारभ्रमाः कटुकास्यत्वं हरितहारिद्रत्वं च नखनयनवदनत्वं मूत्रवर्चसाम् अपि चोदरं नीलपीतहारिद्रहरितताम्रराजीशिरावनद्धं दह्यते दूयते दूप्यते ऊष्मायते स्विद्यते क्लिद्यते मृदुस्पर्शं क्षिप्रपाकं च भवति एतत् पित्तोदरमिति विद्यात्। अव्यायामद्दिवास्वप्नस्वाद्वतिस्निग्धपिच्छिलैः दधिदुग्धोदकानूपमांसैश्चाप्यति सेवितैः क्रुद्धेन श्लेष्मणा स्रोतस्वावृतेष्वावृतो निलः तमेव पीडयन् कुर्यादुदरं बहिरन्त्रगः। तस्य रूपाणि गौरवारोचकाविपाकाङ्गमर्दाः सुप्तिः पाणिपादमुष्कोरुशोफः उत्क्लेशनिद्राकाशश्वासाः शुक्लत्वं च नखनयनवदनत्वं मूत्रवर्चसाम् अपि चोदरं शुक्लराजीशिरासन्ततं गुरुस्तिमितं स्थिरं कठिनं च भवति एतत् श्लेष्मोदरमिति विद्यात्। दुर्बलाग्नेरपथ्याम विरोधि गुरुभोजनैः स्त्रीदत्तैश्च रजोरोम विण्मूत्रास्थिनखादिभिः विषैश्च मन्दैर्वाताद्याः कुपिताः संचयन्त्रयः शनैः कोष्ठे प्रकुर्वन्तो जनयन्त्युदरं नृणाम्। तस्य रूपाणि सर्वेषामेव दोषाणां समस्तानि लिङ्गानि उपलभ्यन्ते वर्णाश्च सर्वे नखादिषु उदरमपि नानावर्णराजीशिरासन्ततं भवति एतत् सन्निपातोदरमिति विद्यात्। अशितस्यातिसंक्षोभाद्यानयानातिचेष्टितैः अतिव्यवायभाराध्वमनव्याधिकर्षणैः वामपार्श्वाश्रितः प्लीहा च्युतः स्थानात् प्रवर्धते शोणितं वा रसादिभ्यो विवृद्धं तं विवर्धयेत्। तस्य प्लीहा कठिनोऽष्ठिलेवादौ वर्धमानः कच्छपसंस्थान उपलभ्यते स चोपेक्षितः क्रमेण कुक्षिं जठरमग्न्यधिष्ठानै च परिक्षिपन् उदरमभिनिर्वर्तयति। तस्य रूपाणि दौर्बल्यारोचकाविपाकवर्चोमूत्रगृहतमः प्रवेश पिपासाङ्गमर्दच्छर्दिमूर्च्छाङ्गसाद कासश्वास मृदुज्वरानाहाग्निनाश कार्श्यास्य वैरस्य पर्वभेद कोष्ठवातशूलानि अपि चोदरमरुणवर्णं विवर्णं वा नीलहरितहारिद्रराजिमद्भवति। एवमेव यकृदपि दक्षिणपार्श्वस्थं कुर्यात् तुल्यहेतुलिङ्गौषधत्वात् तस्य प्लीहजठर एव अवरोध इति। एतत् प्लीहोदरमिति विद्यात्। पक्ष्मबालैः सहान्नेन भुक्तैर्बद्धायने गुदे उदावर्तैस्तथार्षोभिरन्त्रसम्मूर्च्छनेन वा अपानो मार्गसंरोधाद् हत्वाग्निं कुपितोऽनिलः वर्चः पित्तकफान् रुद्ध्वा जनयत्युदरं ततः। तस्य रूपाणि तृष्णादाहज्वरमुखतालुशोषोरुसाद कासश्वासदौर्बल्यारोचकाविपाक वर्चोमूत्रसङ्गाद्मानच्छर्दिक्षवथुशिरोरुन्नाभिगुदशूलानि अपि चोदरं मूढवातं स्थिरमरुणं नीलराजिशिरावनद्धराजिकं वा प्रायो नाभ्युपरि गोपुच्छवदभिनिर्वर्तत इति। एतत् बद्धगुदोदरमिति विद्यात्। शर्करातृणकाष्ठास्थिकण्टकैरन्नसंयुतैः भिद्येतान्त्रं यदा भुक्तैर्जृम्भयात्यशनेन वा पाकं गच्छेद्रसस्तेभ्यश्छिद्रेभ्यः प्रस्रवद्बहिः पूरयन् गुदमन्त्रै च जनयत्युदरं ततः। तस्य रूपाणि तदधोनाभ्याः प्रायोऽभिवर्धमानमुदकोदरं भवति यथा बलं च दोषाणां रूपाणि दर्शयति। अपि चातुरः सलोहितनीलपीतपिच्छिलकुणपगन्ध्यामवर्च उपवेशते हिक्काश्वासकासतृष्णाप्रमेहारोचकाविपाक दौर्बल्यपरीतश्च भवति। एतत् छिद्रोदरमिति विद्यात्। स्नेहपीतस्य मन्दाग्नेः क्षीणस्यातिकृशस्य वा
अत्यम्बुपानान्नष्टेऽग्नौ मारुतः क्लोम्नि संस्थितः स्रोतः सुरुद्धमार्गेषु कफश्चोदकमूर्च्छितः वर्धयेतान् तदेवाम्बु स्वस्थानादुदरायतौ तस्य रूपाणि अनन्नकाङ्क्षा पिपासा गुदस्राव शूल श्वासकासदौर्बल्यानि अपि चोदरं नानावर्णराजिशिरासन्ततमुदकपूर्णद्रुतिक्षोभसंस्पर्शं भवति एतदुदकोदरमिति विद्यात् तत्र अचिरोत्पन्नमनुपद्रवमनुदकप्राप्तमुदरं त्वरमाणश्चिकित्सेत् उपेक्षितानां येषान् दोषाः स्वस्थानादपवृत्ता परिपाकाद् द्रवीभूताः सन्धीन् स्रोतांसि च उपक्लेदयन्ति स्वेदश्च बाह्येषु स्रोतस्सु प्रतिहतगतिस्तिर्यगवतिष्ठमानस्तदेवोदकमाप्याययति तत्र पिच्छोत्पत्तौ मण्डलमुदरं गुरुस्तिमितमाकोठितशब्दं मृदुस्पर्शमपगतराजीकमाक्रान्तं नाभ्यामेवोपसर्पति ततोऽनन्तरमुदकप्रादुर्भावः तस्य रूपाणि कुक्षेरतिमात्रवृद्धिः शिरान्तर्धानगमनम् उदकपूर्णद्रुतिसंक्षोभसंस्पर्शत्वं च तदातुरमुपद्रवाः स्पृशन्ति छर्दतीसारतमकतृष्णाश्वासकास हिक्का दौर्बल्य पार्श्वशूलारुचिस्वरभेदमूत्रसङ्गादयः तथाविधमचिकित्स्यं विद्यादिति भवन्ति चात्र वातात् पित्तात् कफात् प्लीन्नः सन्निपातात् तथोदकात् परं परं कृच्छ्रतरमुदरं भिषगादिशेत् पक्षाद्बद्धगुदन्तूर्ध्वं सर्वै जातोदकं तथा प्रायो भवत्यभावाय छिद्रान्त्रं चोदरं नृणाम् शूनाक्षं कुटिलोपस्थमुपक्लिन्नतनुत्वचं बलशोणितमांसाग्निपरीक्षीणं च वर्जयेत् श्वयथुः सर्वमर्मोत्थः श्वासो हिक्कारुचिः सतृट् मूर्च्छाच्छर्दिरतिसारो निहन्त्युदरिणं नरम् जन्मनैवोदरं सर्वं प्रायः कृच्छ्रतमं मतं बलिनस्तदजाताम्बु यत्नसाध्यं नवोत्थितम् अजातशोथमरुणं सशब्दं नातिभारिकं सदा गुडगुडायच्च शिराजालगवाक्षितम् नाभिं विष्टभ्य पायौ तु वेगं कृत्वा प्रणश्यति हृन्नाभिवङ्क्षणकटिगुदप्रत्येकशूलिनः कर्कशं सृजतो वातन्नातिमन्दे च पावके लोलस्या विरसे चास्ये मूत्रेऽल्पे संहते विषि अजातोदकमित्येतैर्लिङ्गैर्विज्ञाय तत्त्वतः उपाक्रमेद्भिषग्दोषबलकालविशेषवित् वातोदरं बलमतः पूर्वं स्नेहैरुपाचरेत् स्निग्धाय स्वेदिताङ्गाय दद्यात् स्नेहविरेचनम् हृते दोषे परिम्लानं वेष्टयेद्वाससोदरं तथास्यानवकाशत्वाद्वायुर्नाद्मापयेत् पुनः दोषातिमात्रोपचयात् स्रोतो मार्गनिरोधनात् सम्भवत्युदरं तस्मान्नित्यमेव विरेचयेत् शुद्धं संसृज्य च क्षीरं बलार्थं पाययेत्तु तं प्रागुत्क्लेशान्निवर्त्यै च बले लब्धे क्रमात्पयः यूषैरसैर्वा मन्दाम्ललवणैरेधितानलं सोदावर्तं पुनः स्निग्धं स्विन्नमास्थापयेन्नरम् स्फुरणाक्षेपसन्ध्यस्थि पार्श्वपृष्ठत्रिकार्तिषु दीप्ताग्निं बद्धविड्वातं रूक्षमप्यनुवासयेत् तीक्ष्णाधोभागयुक्तोऽस्य निरूहो दाशमूलिकः वातघ्नाम्लश्रुतैरण्डतिलतैलानुवासनम् अविरेच्यन्तु यं विद्याद्दुर्बलं स्थविरं शिशुं सुकुमारं प्रकृत्याल्पदोषं वाथोल्बणानिलम् तं भिषक्शमनैः सर्पिर्यूषमांसरसौदनैः बस्त्यभ्यङ्गानुवासैश्च क्षीरैश्चोपाचरेद्बुधः पित्तोदरे तु बलिनं पूर्वमेव विरेचयेत् दुर्बलं त्वनुवास्यादौ शोधयेत् क्षीरबस्तिना
संजातबलकायाग्निं पुनः स्निग्धं विरेचयेत् पयसा सत्रिवृत्कल्केनोरुबूकश्रुतेन वा सातलात्रायमाणाभ्यां श्रुतेनारग्वधेन वा सकफे वा समूत्रेण सवाते तिक्तसर्पिषा पुनः क्षीरप्रयोगञ्च बस्तिकर्म विरेचनं क्रमेण ध्रुवमातिष्ठन् युक्तः पित्तोदरं जयेत् स्निग्धं स्विन्नं विशुद्धं तु कफोदरिणमातुरं संसर्जयेत् कटुक्षारयुक्तैरन्नैः कफापहैः गोमूत्रारिष्टपानैश्च चूर्णायस्कृतिभिस्तथा सक्षारैस्तैलपानैश्च शमयेत्तु कफोदरम् सन्निपातोदरे सर्वा यथोक्ताः कारयेत् क्रियाः सोपद्रवन्तु निर्वृत्तं प्रत्याख्येयं विजानता उदावर्तरुजानाहैर्दाहमोहतृषाज्वरैः गौरवारुचिकाठिन्यैश्चानिलादीन् यथाक्रमम् लिङ्गैः प्लीन्यधिकान् दृष्ट्वा रक्तैः चापि स्वलक्षणैः चिकित्सां सम्प्रकुर्वीत यथा दोषं यथा बलम् स्नेहं स्वेदं विरेकञ्च निरूहमनुवासनं समीक्ष्य कारयेद्बाहौ वामे वा व्यधयेत् शिराम् षट्पलं पाययेत् सर्पिः पिप्पलीर्वा प्रयोजयेत् सगुणामभयां वापि क्षारारिष्टगणांस्तथा एष क्रियाक्रमः प्रोक्तो योगान् संशमनाय शृणु पिप्पलीनागरन्दन्ति चित्रकं द्विगुणाभयम् विडङ्गांशयुतं चूर्णमेतदुष्णाम्बुना पिबेत् विडङ्गै चित्रकं शुण्ठीं सघृतां सैन्धवं वचाम् दग्ध्वा कपाले पयसा गुल्मप्लीहापहं पिबेत् रोहितकलतानां तु काण्डकानभयाजले मूत्रे वा सुनुयात्तच्च सप्तरात्रस्थितं पिबेत् कामला गुल्ममेहार्षः प्लीह सर्वोदरक्रिमीन् सहन्याज्जाङ्गलरसैर्जीर्णे स्याच्चात्र भोजनं रोहितकत्वचः कृत्वा फलानां पञ्चविंशतिम् कोलद्विप्रस्थसंयुक्तं कषायमुपकल्पयेत् फलिकैः पञ्चकोलैस्तु तैः सर्वैश्चापि तुल्यया रोहितकत्वचापिष्टैर्घृतप्रस्थं विपाचयेत् प्लीहाभिवृद्धिं शमयत्येतदाशु प्रयोजितम् तथा गुल्मोदरश्वास कृमिपाण्डुत्वकामलाः अग्निकर्म च कुर्वीत वृषग्वातकफोल्बणे पैत्तिके जीवनीयानि सर्पिंषि क्षीरबस्तयः रक्तावसेकः संशुद्धिः क्षीरपानैः च शस्यते यूषैर्मांसरसैश्चापि दीपनीयसमायुतैः यकृतिप्लीहवत् सर्वं तुल्यत्वाद्भेषजं मतम् लघून्यन्नानि संसृज्य दद्यात् प्लीहोदरेऽभिषक् स्विन्नाय बद्धोदरिणे मूत्रतीक्ष्णौषधान्वितम् सतैललवणं दद्यान्निरूहं सानुवासनं परिस्रंसीनि चान्नानि तीक्ष्णै चैव विरेचनम् उदावर्तहरं कर्म कार्यं वातघ्नमेव च छिद्रोदरं मृते स्वेदाच्छ्लेष्मोदरवदाचरेत् जातैः जातैः जलं श्राव्यमेवं तद्यापयेद्भिषक् तृष्णाकाशज्वरार्तन्तु क्षीणमांसाग्निभोजनम् वर्जयेच्छ्वासिनं तद्वच्छूलिनं दुर्बलेन्द्रियम् अपान्दोषहराण्यादौ प्रदद्यादुदकोदरे मूत्रयुक्तानि तीक्ष्णानि विविधक्षारवन्ति च दीपनीयैः कफघ्नैश्च तमाहारैरुपाचरेत् द्रवेभ्यश्चोदकादिभ्यो न्यच्छेदनुपूर्वशः सर्वमेवोदरं प्रायो दोषसङ्घातजं मतम् तस्मात् त्रिदोषशमनीं क्रियां सर्वत्र कारयेत् दोषैः कुक्षौ हि सम्पूर्णे वह्निर्मन्दत्वमृच्छति तस्मात् भोज्यानि दीपनानि लघूनि च
रक्तशालीन् यवान्मुद्गान् जाङ्गलांश्च मृगद्विजान् पयोमूत्रासवारिष्टान् मधुसीधुन् तथासुरां यवागुमोदनं वापि यूषैरद्याद्रसैरपि मन्दाम्लस्नेहकटुभिः पञ्चमूलोपसाधितैः औदकानूपजं मांसं शाकं पिष्टकृतं तिलान् व्यायामाध्वद्दिवास्वप्नं यानयानै च वर्जयेत् तथोष्णलवणाम्लानि विदाहीनि गुरूणि च नाद्यादन्नानि जठरी तोयपानै च वर्जयेत् नातिसान्द्रं हितं पाने स्वादुतक्रमपेलवम् त्र्यूषणक्षारलवणैर्युक्तं तु निचयोदरी वातोदरी पिबेत्तक्रं पिप्पलीलवणान्वितं शर्करामधुकोपेतं स्वादुपित्तोदरी पिबेत् यवानी सैन्धवा जाजी व्योषयुक्तं कफोदरी पिबेन्मधुयुतं तक्रं कवोष्णं नातिपेलवं मधुतैलवचाशुण्ठी शताह्वा कुष्ठसैन्धवैः युक्तं प्लीहोदरी जातं सव्योषन्तूदकोदरी बद्धोदरी तु हपुषा यवान्यजाजिसैन्धवैः पिबेच्छिद्रोदरी तक्रं पिप्पलीक्षौद्रसंयुतं गौरवारोचकार्तानां समन्दाग्न्यतिसारिणां तक्रं वातकफार्तानाममृतत्वाय कल्पते शोफानाहार्तितृण्मूर्च्छा पीडिते कारभं पयः शुद्धानां क्षामदेहानां गव्यञ्छागं समाहिषं देवदारुपलाशार्कहस्तिपिप्पलिशिग्रुकैः साश्वगन्धैः सगोमूत्रैः प्रदीह्यादुदरं समैः वृश्चिकालीं वचाङ्कुष्ठं पञ्चमूलीं पुनर्नवाम् भूतिकन्नागरन्धान्यै जले पक्त्वावसेचयेत् पलाशं कतृणं रास्नान् तद्वत् पक्त्वावसेचयेत् मूत्राण्यष्टावुदरिणां सेके पाने च योजयेत् रूक्षाणां बहुवातानां तथा संशोधनार्थिनां दीपनीयानि सर्पींषि जठरघ्नानि चक्ष्महे पिप्पलीमूलचव्यचित्रकनागरैः सक्षारैरर्धपलिकैर्द्विप्रस्थं सर्पिषः पचेत् कल्कैर्द्विपञ्चमूलस्य तुलार्धस्वरसेन च दधिमण्डाढकोपेतं तत्सर्पिर्जठरापहं श्वयथुं वातविष्टम्भं गुल्मार्षांसि च नाशयेत् नागरत्रिफलाप्रस्थं घृततैलात् तथाढकं मस्तुनः साधयित्वैतत् पिबेत् सर्वोदरापहम् कफमारुतसम्भूते गुल्मे चैतत् प्रशस्यते चतुर्गुणे जले मूत्रे द्विगुणे चित्रकात्पले कल्के सिद्धं घृतप्रस्थं सक्षारै जठरी पिबेत् यवकोलकुलत्थानां पञ्चमूलरसेन च सुरासौवीरकाभ्यां च सिद्धं वापि पिबेद्घृतम् एभिः स्निग्धाय संजाते बले शान्ते च मारुते स्रस्ते दोषाशये दद्यात् कल्पदिष्टं विरेचनं पटोलमूलं रजनीं विडङ्गन् त्रिफलात्वचम् कम्पिल्लकन्नीलिनी च त्रिवृतां चेति चूर्णयेत् षडाद्यान् कार्षिकान् अन्त्यान् स्त्रींश्च द्वित्रिचतुर्गुणान् कृत्वा चूर्णमतो मुष्टिं गवां मूत्रेण नापिबेत् विरिक्तो मृदुभुञ्जीत भोजनैर्जाङ्गलैरसैः मण्डं पेयाय च पीत्वा नासव्योषं षडहं पयः श्रुतं पिबेत् ततश्चूर्णं पिबेदेवं पुनः पुनः हन्ति सर्वोदराण्येतच्चूर्णैर्जातोदकान्यपि कामलां पाण्डुरोगै च श्वयथुं चापकर्षति पटोलाद्यमिदं चूर्णमुदरेषु प्रपूजितं गवाक्षीं शङ्खिनीं दन्तीं तिल्वकस्य त्वचं वचाम्
पिबेद्राक्षाम्बुगोमूत्रकोलकर्कन्धुसीधुभिः यवानी हपुषा धान्यं त्रिफला चोपकुञ्चिका कारवी पिप्पली मूलमजगन्धा शटीवचा शताह्वा जीरकं व्योषं स्वर्णक्षीरी सचित्रका द्वौक्षारौ पौष्करं मूलं कुष्ठं लवणपञ्चकं विडङ्गै च समांशानि दन्त्याभागत्रयं तथा त्रिवृद्विशाले द्विगुणे सातला स्याच्चतुर्गुणा एतन्नारायणं नाम चूर्णं रोगगणापहम् नैनत्प्राप्यातिवर्तन्ते रोगा विष्णुमिवासुराः तक्रेणोदरिभिः पेयं गुल्मिभिर्बदराम्बुना आनद्धवाते सुरया वातरोगे प्रसन्नया दधिमण्डेन विट्सङ्गे दाडिमाम्बुभिरर्शसैः परिकर्ते सवृक्षाम्लमुष्णाम्बुभिरजीर्णके भगन्दरे पाण्डुरोगे श्वासे कासे गलग्रहे हृद्रोगे ग्रहणीदोषे कुष्ठे मन्देनले ज्वरे दंष्ट्राविषे मूलविषे सगरे कृत्रिमे विषे यथार्हं स्निग्धकोष्ठेन पेयमेतद्विरेचनम् इति नारायणचूर्णम् हपुषां काञ्चन क्षीरीं त्रिफलां कटुरोहिणीं नीलिनीं त्रायमाणां च सातलां त्रिवृतां वचां सैन्धवं काललवणं पिप्पली चेति चूर्णयेत् दाडिमत्रिफलामांसरसमूत्रसुखोदकैः पेयोऽयं सर्वगुल्मेषु प्लीह्नि सर्वोदरेषु च श्वित्रे कुष्ठे सरुजके सवाते विषमाग्निषु शोथार्षः पाण्डुरोगेषु कामलायां हलीमके वातं पित्तं कफं चाशु विरेकात् सम्प्रसादयेत् इति हपुषाद्यै चूर्णम् नीलिनीं निचुलं योषं द्वौक्षारौ लवणानि च चित्रकं च पिबेच्चूर्णं सर्पिषोदरगुल्मनुत् इति नीलिन्याद्यै चूर्णम् क्षीरद्रोणं सुधाक्षीरप्रस्थार्धसहितं दधि जातं विमथ्य तद्युक्त्या त्रिवृत्सिद्धं पिबेद्घृतं तथा सिद्धं घृतप्रस्थं पयस्यष्टगुणे पिबेत् स्नुक्षीरपलकल्केन त्रिवृता षट्पलेन च गुल्मानां गरदोषाणामुदराणां च शान्तये इति स्नूहि क्षीरघृतम् दधिमण्डाढके सिद्धात् स्नुक्षीरपलकल्कितात् घृतप्रस्थात् पिबेन्मात्रां तद्वज्जठरशान्तये एषां चानुपिबेत्पेयां पयो वा स्वादु वा रसम् घृते जीर्णे विरिक्तस्तु कोष्णन्नागरकैः श्रुतम् पिबेदम्बु ततः पेयां यूषं कौलत्थकं ततः पिबेद्रूक्षस्त्र्यहन्त्वेवं भूयो वा प्रतिभोजितः पुनः पुनः पिबेत्सर्पिरानुपूर्व्या तयैव च घृतान्येतानि सिद्धानि विदध्यात् कुशलोऽभिषक् गुल्मानां गरदोषाणामुदराणां च शान्तये पीलुकल्कोपसिद्धं वा घृतमानाः भेदनम् गुल्मघ्नं नीलिनीसर्पिः स्नेहं वा मिश्रकं पिबेत् क्रमान्निर्हृतदोषाणां जाङ्गलप्रतिभोजिनाम् दोषशेषनिवृत्त्यर्थं योगान् वक्ष्याम्यतः परं चित्रकामरदारुभ्यां कल्कं क्षीरेण नापिबेत् मासं युक्तस्तथा हस्ति पिप्पली विश्वभेषजं विडङ्गै चित्रकं दन्ती चव्यं व्योषै च तैः पयः कल्कैः कोलसमैः पीत्वा प्रवृद्धमुदरै जयेत् पिबेत् कषायं त्रिफला दन्तीरोहितकैः श्रुतम् व्योषक्षारयुतैः जीर्णे रसैरद्यात्तु जाङ्गलैः मांसं वा भोजनं भोज्यं सुधाक्षीरघृतान्वितम्
क्षीरानुपानां गोमूत्रेणाभयां वा प्रयोजयेत्। सप्ताहं माहिषं मूत्रं क्षीरै चानन्नभुक् पिबेत्। मासमौष्ट्रं पयश्चागं त्रीन्मासान् व्योषसंयुतं। हरितकी सहस्रं वा क्षीराशी वा शिलाजतु। शिलाजतुविधानेन गुग्गुलं वा प्रयोजयेत्। शृङ्गवेरार्द्रकरसः पाने क्षीरसमो हितः। तैलं रसेन तेनैव सिद्धं दशगुणेन वा। दन्ती द्रवन्ती फलजं तैलं दूष्योदरे हितम्। शूलानाः विबन्धेषु मस्तुयूषरसादिभिः। सरला मधुशिग्रूणां बीजेभ्यो मूलकस्य च। तैलान्यभ्यङ्गपानार्थं शूलघ्नान्यनिलोदरे। स्थैमित्यारुचिर्ल्लासे मन्देऽग्नौ मद्यपाय च। अरिष्टान् दापयेत् क्षारान् कफस्त्यानस्थिरोदरे। श्लेष्मणो विलयार्थं तु दोषं वीक्ष्य भिषग्वरः। पिप्पलीं तिल्वकं हिङ्गु नागरं हस्तिपिप्पलीं। भल्लातकं शिग्रुफलं त्रिफलां कटुरोहिणीम्। देवदारुहरिद्रे द्वे सरलातिविषे वचाम्। कुष्ठं मुस्तं तथा पञ्च लवणानि प्रकल्प्य च। दधिसर्पिर्वसामज्ज तैलयुक्तानि दाहयेत्। अन्नादूर्ध्वमतः क्षाराद् बिडालकपदं पिबेत्। मदिरादधिमण्डोष्ण जलारिष्टसुरासवैः। हृद्रोगं श्वयथुङ्गुल्मं प्लीहार्शो जठराणि च। विसूचिकामुदावर्तं वाताष्ठीलानि च नाशयेत्। क्षारै चाजकरीषाणां श्रुतं मूत्रैर्विपाचयेत्। कार्षिकं पिप्पलीमूलं पञ्चैव लवणानि च। पिप्पलीं चित्रकं शुण्ठीं त्रिफलान् त्रिवृतां वचाम्। द्वौ क्षारौ सातलान् दन्तीं स्वर्णक्षीरीं विषाणिकां। कोलप्रमाणां वटिकां पिबेत् सौवीरसंयुताम्। श्वयथावविपाके च प्रवृद्धे च दकोदरे। भावितानां गवां मूत्रे षष्टिकानां तु तण्डुलैः। यवागुं पयसा सिद्धां प्रकामं भोजयेन्नरं। पिबेदिक्षुरसं चानु जठराणां निवृत्तये। स्वं स्वं स्थानं व्रजन्त्येवं तथा पित्तकफानिलाः। शङ्खिनी स्नुक्त्रिवृद्धन्ति चिरबिल्वादिपल्लवैः। शाकं गाढपुरीषाय प्राग्भक्तं दापयेद्भिषक्। ततोऽस्मै शिथिलीभूतवर्चो दोषाय शास्त्रवित्। दद्यान्मूत्रयुतं क्षीरं दोषशेषहरं शिवम्। पार्श्वशूलमुपस्तम्भं हृद्ग्रहं चापि मारुतः। जनयेद्यस्य तन्तैलं बिल्वक्षारेण पाययेत्। तथाग्निमन्थस्योनाकपलाशतिलनालजैः। बलाकदल्यपामार्गक्षारैः प्रत्येकशः श्रुतैः। तैलं पक्त्वाभिषग्दद्यादुदराणां प्रशान्तये। निवर्तते चोदरिणां हृद्ग्रहश्चानिलोद्भवः। कफे वातेन पित्तेन ताभ्यां वाप्यावृते निले। बलिनः स्वौषधयुतं तैलमेरण्डजं हितं। सुविरिक्तो नरो यस्तु पुनराधमापितो भवेत्। सुस्निग्धैरम्ललवणैर्निरूहैस्तमुपाचरेत्। सोपस्तम्भोऽपि वा वायुराध्मापयति यन्नरम्। तीक्ष्णैः सक्षारगोमूत्रैर्बस्तिभिस्तमुपाचरेत्। क्रियातिवृत्ते जठरे त्रिदोषे चाप्रशाम्यति। ज्ञातीन् स सुहृदोदारान् ब्राह्मणान् नृपतीन् गुरून्। अनुज्ञाप्य भिषक्कर्म विदध्यात् संशयं ब्रुवन्। अक्रियायां ध्रुवो मृत्युः क्रियायां संशयो भवेत्।
एवमाख्याय तस्येदमनुज्ञातः सुहृद्गणैः। पानभोजनसंयुक्तं विषमस्मै प्रयोजयेत्, यस्मिन् वा कुपितः सर्पो विसृजेद्धि फले विषम्। भोजयेत्तदुदरिणं प्रविचार्य भृशग्वरः, तेनास्य दोषसङ्घातः स्थिरो लीनो विमार्गगः। विषेणाशु प्रमाथित्वाद् आशु भिन्नः प्रवर्तते, विषेण ऋतदोषन्तं शीताम्बुपरिषेचितम्। पाययेत भिषग्दुग्धं यवागुं वा यथा बलम्, त्रिवृन्मण्डूकपर्ण्योश्च शाकं स यववास्तुकम्। भक्षयेत् कालशाकं वा स्वरसोदकसाधितं, विरम्ललवणस्नेहं स्विन्नास्विन्नमनन्नभुक्। मासमेकं ततश्चैव तृषितः स्वरसं पिबेत्, एवं विनिर्हृते दोषे शाकैर्मासात् परन्ततः। दुर्बलाय प्रयुञ्जीत प्राणभृत् कारभं पयः, इदं तु शल्यहर्तॄणां कर्म स्याद्दुष्टकर्मणाम्। वामं कुक्षिं मापयित्वा नाभ्यधश्चतुरङ्गुलं, मात्रायुक्तेन शस्त्रेण पाटयेन्मतिमान् भिषक्। विपाट्यान्त्रं ततः पश्चाद्वीक्षबद्धक्षतान्त्रयोः, सर्पिषाभ्यज्य केशादीनवमृज्य विमोक्षयेत्। मूर्छनाद्यच्च सम्मूढमन्त्रं तच्च विमोक्षयेत्, छिद्राण्यन्त्रस्य तु स्थूलैर्दंशयित्वा पिपीलिकैः। बहुशः सङ्गृहीतानि ज्ञात्वाच्छित्वा पिपीलिकान्, प्रतियोगैः प्रवेश्यान्त्रं प्रेयैः सीव्येद्व्रणं ततः। तथा जातोदकं सर्वमुदरं व्यधयेद्भिषक्, वामपार्श्वे त्वधो नाभेर्नाडीन् दत्त्वा च गालयेत्। विस्राव्य च विमृद्यैतद्वेष्टयेद्वाससोदरं, तथा बस्तिविरेकाद्यैर्म्लानं सर्वं च वेष्टयेत्। निःसृते लङ्घितः पेयामस्नेहलवणां पिबेत्, अतः परन्तु षण्मासान् क्षीरवृत्तिर्भवेन्नरः। त्रीन्मासान् पयसा पेयां पिबेत्, त्रीश्चापि भोजयेत्। श्यामाकं कोरदूषं वा क्षीरेणालवणं लघु, नरः संवत्सरेणैवं जयेत्प्राप्तं जलोदरम्। प्रयोगाणाञ्च सर्वेषामनुक्षीरं प्रयोजयेत्, दोषानुबन्धरक्षार्थं बलस्थैर्यार्थमेव च। प्रयोगापचिताङ्गानां हितं युदरिणां पयः, सर्वधातुक्षयार्तानां देवानाममृतं यथा। तत्र श्लोकौ हेतुं प्राग्रूपमष्टानां लिङ्गं व्याससमासतः, उपद्रवान् गरीयस्त्वं साध्यासाध्यत्वमेव च। जाताजाताम्बुलिङ्गानि चिकित्साय चोक्तवान् ऋषिः, समासव्यासनिर्देशैरुदराणां चिकित्सिते। इत्यग्निवेशकृते तन्त्रे अप्राप्ते दृढबलपूरिते चिकित्सास्थाने उदरचिकित्सितं नाम 13 अध्यायः।